सर्वेभ्यः नमस्कारः। अहमस्मि वैष्णवी। नागपुरे सम्पन्ने पुस्तकलोकार्पणसमारोहस्य अवसरे राष्ट्रीयस्वयंसेवकसङ्घस्य सर्वकार्यवाहः मोहन् भगवत्वर्यः देशे वर्तमानां भाषायां प्रवृत्तिं विषये चिन्तां प्रकटितवन्तः। ते अवदन् यत् केचन भारतीयाः स्वस्य स्वदेशीयभाषां मातृभाषां च शनैः विस्मरतः सन्ति इति। तथा च अद्यतनबालकाः स्वमातृभाषायाः सरलतमपदानि अपि न ज्ञातुमर्हन्ति इति। भगवत्वर्यः अवदन् यत् भारतस्य संस्कृतभाषा विदेशेषु विशेषतः अमेरिकादेशीयैः प्राध्यापकैरपि अधुना अध्याप्यते, यत् वस्तुतः भारतीयैरपि विश्वाय बोधनीयमासीत्। ते निर्दिशन्ति स्म यत् नित्यजीवने बालकाः मातृभाषायाः स्थाने आङ्ग्लभाषां मिश्रयित्वा भाषन्ते, येन कारणेन स्वभाषाज्ञानस्य ह्रासः दृश्यते। आङ्ग्लमाध्यमस्य अध्ययनं दोषमयं नास्ति, किन्तु स्वमातृभाषायाः परित्यागः, भारतीयभाषायाः अवहेलनं च वास्तविकः अपराधः भवति इति ते उक्तवन्तः। नमस्ते।